अथ द्विपञ्चाशः सर्गः। गङ्गावतरणम्। प्रभातायान्तु शर्वर्यां पृथुवक्षा महायशाः उवाच रामः सौमित्रीं लक्ष्मणं शुभलक्षणं। प्रभातायान्तु शर्वर्यां पृथुवक्षा महायशाः उवाच रामः सौमित्रीं लक्ष्मणं शुभलक्षणम्। भास्करोदयकालोऽसौ गता भगवती निशाम् असौ सुकृष्णो विहगः कोकिलस्तात कूजति। बर्हिणानाञ्च निर्घोषः श्रूयते नदतां वने तरावजाह्नवीं सौम्यां शीघ्रगां सागरङ्गमाम्। विज्ञाय रामस्य वचः सौमित्रे मित्रनन्दनः गुहमामन्त्य सूतञ्च सोतिष्ठद्भ्रातुरग्रतः। स तु रामस्य वचनं निशम्य प्रतिगृह्य च स्थपतिस्तूर्णमाहूय सजीवान् इदमब्रवीत्। अस्य वाहनसंयुक्तां कर्णग्राहवतीं शुभां सुप्रतारां दृढां तीर्थे शीघ्रं नावमुपाहराम्। तं निशम्य गुहादेशं गुहमात्यगणो महान् उपोह्य रुचिरां नावं गुहाय प्रत्यवेदयत्। ततः स प्राञ्जलिर्भूत्वा गुहो राघवमब्रवीत् उपस्थितेयं नोर्देव भूयः किं करवाणि ते। तवामरसुतप्रख्यां तर्तुं सागरगां नदीं नौरियं पुरुषव्याघ्रां तां त्वमारोह सुव्रताम्। अथोवाच महातेजां रामो गुहमिदं वचः कृतकामोऽस्मि भवतां शीघ्रमारोप्यतामिति। ततः कलापान् सन्नह्यां खड्गो बद्ध्वा च धन्विनौ जग्मतुर्येण तौ गङ्गां सीतया सह राघवो। राममेवं तु धर्मज्ञाम् उपगम्य विनीतवत् किमहं करवाणीति सूतः प्राञ्जलिरब्रवीत्। ततो ब्रवीद्दाशरथिः सुमन्त्रं स्पृशन् करेणोत्तमदक्षिणेन सुमन्त्रशीघ्रं पुनरेव याहि राज्ञः सकाशे भव चाप्रमत्तः। निवर्तस्वेत्युवाचैनं एतावद्य कृतं मम रतं विहाय पद्भ्यान्तो गमिष्यामो महावनम्। आत्मानं त्वभ्यनुज्ञातम् अवेक्ष्यार्थः सारथिः सुमन्त्रपुरुषव्याघ्राम् ऐक्ष्वाकमिदमब्रवीत्। नातिक्रान्तमिदं लोके पुरुषेणेह केनचित् तव सभ्रातृभार्यस्यां वासः प्राकृतवद्वने। न मन्ये ब्रह्मचर्येस्ते स्वधीते वा फलोदयः मार्दवार्जवयोर्वापे त्वाञ्चेद्व्यसनवागतम्। सह राघवैदेह्यां भ्रात्रा चैव वने वसन् त्वं गतिं प्राप्स्यसे वीर त्रीन् लोकांस्तु जयन्निव। वयं खलु हता नाम यत्त्वयाप्युपवञ्चितोः कैकेय्या वशमेष्यामः पापाय दुःखभागिनः। इति ब्रुवन्नात्मसमं सुमन्तः सारथिस्तदा दृष्ट्वा दूरगतं रामं दुःखार्तोरुरुदे चिरम्। ततस्तु विगते बाष्पे सूतं पृष्ठोदकं शुचिं रामस्तु मधुरं वाक्यं पुनः पुनरुवाच तम्।
इक्ष्वाकूणां त्वया तुल्यं सुहृदं नोपलक्ष्ये यथा दशरथो राजा मान्न शोचेत् तथा कुरु। शोकोपहतचेताश्च वृद्धश्च जगति पतिः कामभारावसन्नश्च तस्माद् एतद्ब्रवीमि ते। यद्यदाज्ञापयेत् किञ्चित् स महात्मा महीपतिः कैकेय्या प्रियकामार्थं कार्यं तद्विशङ्कया। एतदर्थं हि राज्यानि प्रशासति नराधिपाः यदेषां सर्वकृत्येषु मनो न प्रतिहन्यते। यद्यचा स महाराजो नालीकमधिगच्छति न च ताप्यति दुःखेन सुमन्त्रकुरुतस्तथा। अदृष्टदुःखं राजानं वृद्धमार्यं जितेन्द्रियं ब्रूजात्मविवाद्यैव मम हेतोरिदं वचः। नैवाहमनुशोचामि लक्ष्मणो न च मैथिली अयोध्यायाच्युताश्चेति वने वत्सामहेति च। 14 वर्षेषु निवृत्तेषु पुनः पुनः लक्ष्मणं माञ्च सीताञ्च द्रक्ष्यसे क्षिप्रमागतान्। एवमुक्त्वा तु राजानं मातरञ्च सुमन्त्रमे अन्याश्च देवी सहिताः कैकेयी च पुनः पुनः। आरोग्यं ब्रूहि कौसल्या अथ पादाभिवन्दनं सीताया ममचार्यस्य वचनाल्लक्ष्मणस्य च। ब्रूजाश्च हि महाराजं भरतं क्षिप्रमाणयाम् आगतश्चापि भरतः स्थाप्यो नृपमते पदे। भरतञ्च परिष्वज्य यौवराज्येऽभिषिच्यताम् आत्मसन्तापजं दुःखं नत्वामभिभविष्यति। भरतश्चापि वक्तव्यो यथा राजनिवर्तसे तथा मातृषु वर्तेताः सर्वेष्वाविशेषतः। यथा च तव कैकेये सुमित्रा च विशेषतः तथैव देवे कौसल्या मम माता विशेषतः। तातस्य प्रियकामेन युवराज्यमवेक्षता लोकयोरुभयोश्चक्यं नित्यदा सुखमेदितम्। निवर्त्यमानो रामेण सुमन्त्रः शोककर्षितः तत्सर्वं वचनं श्रुत्वा स्नेहात् काकुत्स्थमब्रवीत्। यदहं नोपचार्येण ब्रूयां स्नेहाद् अविक्लवम् भक्तिमानिति तत्तावद्वाक्यं त्वं क्षन्तुमर्हसि। कथं ह्येतद्विहीनोऽहं प्रतियास्यामि तां पुरीं तव दाविद्वियोगेन पुत्रशोकाकुलामिवाम्। स राममपि तावन्मे रथं दृष्ट्वा तदा जनाः विना रामं रथं दृष्ट्वा विदीर्येतापि सा पुरीं। दैन्यं हि नगरे गच्छेत् दृष्ट्वा शून्यमिमं रथं सूतावशेषं स्वं सैन्यं हतवीरमिहाहवे। दूरोऽपि निवसन्तं त्वां मानसेनाग्रतः स्थितं चिन्तयन्त्योऽद्य नूनं त्वां निराहाराः कृताः प्रजाः। दृष्टं तद्य त्वया राम यादृशं त्वत्प्रवासने प्रजानां सङ्कुलं वृत्तं तच्छोकक्लान्तचेतसाम्। आर्तनादो हि यः पौरैः उन्मुक्तत्वत्प्रवासने सरथं मां निशाम्यैव कुर्युः क्षतगणुं ततः।
अहं किञ्चापि वक्ष्यामि देवीं तव सुतो मया नीतोऽसौ मातुलकुलं सन्तापं मा कृथा इति। असत्यमपि नैवाहं ब्रूयां वचनमीदृशं कथमप्रियमेवाहं ब्रूयां सत्यमिदं वचः। मम तावन्नियोगस्तात् त्वद्बन्धुजनवाहिनः कथं रथं त्वया हीनं प्रवेक्षन्ति वयोत्तमाः। तन्न शक्याम्यहं गन्तुम् अयोध्यां त्वद्धृतेन घां वनवासानुयानायां मामनुज्ञातुमर्हति। यदि वे याचमानस्य त्यागमेव करिष्यसि सरथोऽग्निं प्रवेक्ष्यामि त्यक्तमात्रहि त्वया भविष्यन्ति वने यानि तवो विघ्नकराणि च रथेन प्रतिपादिष्ये तानि सत्त्वानि राघवा। त्वत्कृतेन मया स्वाप्तं रथचर्याकृतं सुखम् आशंसे त्वत्कृतेनाहं वनवासकृतं सुखम्। प्रसीदेच्छामि ते रण्ये भवितुं प्रत्यनन्तरः प्रीत्या विहितमिच्छामि भव मे प्रत्यनन्तरः। इमे चापि हया वीरा यदि ते वनवासिनः परिचर्यां करिष्यन्ते प्राप्स्यन्ति परमां गतिम्। तव शुश्रूषणं मूर्ध्ना करिष्यामि वने वसन् अयोध्यां देवलोकं वा सर्वथा प्रजहाम्यहम्। नै शक्या प्रवेष्टुं सा मयायोध्या त्वया विना राजधानी महेन्द्रस्य यथा दुष्कृतकर्मणां वनवासे क्षयं प्राप्ते ममैष हि मनोरथः यदनेना रथेनैव त्वां वहेयं पुरीं पुनः। 14 वर्षाणि सह्यसत्या त्वया नवने क्षणभूतानि यास्यन्ति शतसङ्ख्यान्यतोऽन्यथा। भृत्यवत्सलतिष्ठन्तं भर्तृपुत्रगते पथि भक्तं भृत्यं स्थितं स्थित्यां त्वन्न मां हातुमर्हसि। एवं बहुविधं दीनं याचमानं पुनः पुनः रामो भृत्यानुकम्पितो सुमन्त्रमिदमब्रवीत्। जानामि परमां भक्तिं मयि ते भर्तृवत्सलां शृणु चापि यदर्थं त्वां प्रेषयामि पुरीमितः। नगरे त्वां गतं दृष्ट्वा जननी मे यवीयसी कैकेय्ये प्रत्ययं गच्छेद् इति रामो वनं गतः। परितुष्टा हि सा देवी वनवासं गते मयीं राजानं नातिशङ्केतां मिथ्यावादीति धार्मिकम्। एष मे प्रथमः कल्पो यदम्बा मे यवीयसी भरतारक्षतं स्पीतं पुत्रराज्यमवाप्नुयोत्। मम प्रियार्थं राज्ञश्च सरतस्त्वं पुरीं व्रजां सन्दिष्टश्च यानार्थां स्तान् ब्रूयास्तथा तथाम्। इत्युक्त्वा वचनं सूतं सान्तयित्वा पुनः पुनः गुहं वचनमक्लीभो रामो हेतुमदब्रवीत्। नेदानीं गुहयोग्योऽयं वासो मे सजने वने अवश्यं व्याष्ट्रमे वासः कर्तव्यस्तद्गतो विधिः। सोऽहं गृहीत्वा नियमं तपस्वी जनभूषणं हितकामः पितुर्भूयः सीताया लक्ष्मणस्य च
जटाः कृत्वा गमिष्यामि निघ्रोदक्षीरमानयां तत्क्षीरं राजपुत्राय गुहः क्षिप्रमुपाहरत् लक्ष्मणस्यात्मनश्चैव रामस्तेनाकरोज्जटाः दीर्घबाहोर्नरव्याघ्रो जटिलत्वमधारयत् तौ तदा क्षीरवसनौ जटामण्डलधारिणौ अशोभेतां ऋषिसमौ भ्रातरौ रामलक्ष्मणौ ततो वैखानसंमार्गम् आस्थितः सः लक्ष्मणः व्रतमादिष्टवान् रामः सहायं गुहमब्रवीत् अप्रमत्तो बले कोशे दुर्गे जनपदे तथा भवेता गुहराज्यं ह्ये दुरारक्षतमं मतम् ततस्तं समनुज्ञाय गुहमिक्ष्वाकुनन्दनः जगामतोर्णमव्यग्रः सभार्यः सह लक्ष्मणः स तु दृष्ट्वा नदीतीरे नावमिक्ष्वाकुनन्दनः तितीर्षोः शीघ्रगां गङ्गाम् इदं लक्ष्मणमब्रवीत् आरोहत्वं नरव्याघ्र स्थितां नाभमिमां शनैः सीतां चारोपयान् वक्षं परिगृह्य मनस्विनीं सभ्रातुः शासनं श्रुत्वा सर्वमप्रतिकूलयन् आरोप्य मैथिलीं पूर्वम् आरोहात्मवांस्ततः अतारुरोह तेजस्वे स्वयं लक्ष्मणपूर्वजः ततो निषादाधिपते गुहो ज्ञाते न चोदयत् राघवोऽपि महातेजा नावमारुह्यतां ततः ब्रह्मवत् क्षत्रवच्चैव जजापहितमात्मनः आचम्य च शास्त्रं नदीं तां सहसीतया प्राणमत्प्रीतिसंवृष्टो लक्ष्मणश्चामितप्रभः अनुज्ञाय सुमन्त्रं च सबलं च विवतं गुहम् आस्ताय नावं रामस्तु चोदयामासभाविकान् ततस्तैश्चोदिताः सानौ कर्णधारसमाहितां शिवस्य वेगाभिहतां गङ्गासलिलमत्यगात् मध्यन्तसुमनुप्राप्य भागीरथ्यास्तनिन्दितां वैदेही प्राञ्जलिर्भूत्वा तां नदीमिदमब्रवीत् पुत्रो दशरथस्यायं महाराजस्य धीमतः निदेशं पारयित्वेमं गङ्गे त्वदभिरक्षितः 14 वर्षाणि समग्राण्युष्य कानने भ्रात्रा सह मया चैव पुनः प्रत्यागमिष्यति ततस्त्वां देवि सुभगे क्षेमेण पुनरागतां यक्षे प्रमुदिता गङ्गे सर्वकामसमृद्धिनी त्वं हि त्रिपथगा देवी ब्रह्मलोकं समीक्षसे भार्या चोदधिराजस्य लोकेऽस्मिन् सम्प्रदिश्यसे सा त्वां देवी नमस्यामि प्रशंसामि च वो वने प्राप्तराज्ये नरव्याघ्रे शिवेन पुनरागते गवां शतसहस्राणि वस्त्राण्यन्नं च पेशलं ब्राह्मणेभ्यः प्रदास्यामि तव प्रियचिकीर्षयाम् सुरागटसहस्रेण मांसभूतौ धनेन च यक्षे त्वां प्रयता देवे पुरीं पुनरुपागताम् यानि त्वत्तीरवासीनि दैवतानि वसन्ति च तानि सर्वाणि यक्षामि तीर्थान्यायतनानि च
पुनरेव महाबाहो मया भ्रात्रा च संगतः अयोध्यां वनवासात्तो प्रविशत् वनघोनघे तथा सम्भाषमाणा सा सीता गङ्गामनिन्दितां दक्षिणं तीरं क्षिप्रमेवाभ्युपागमत् तीरं तु सुमनुप्राप्य नाम हित्वा नरर्षभः प्रातिष्ठतः भ्रात्रां वैदेक्या च परन्तपः अथाब्रवीन् महाबाहुः सुमित्रानन्दवर्धनं भवसंरक्षणार्थायां सजने विजनेऽपि वाम् अवश्यं रक्षणं कार्यम् अदृष्टे विजने वने अग्रतो गच्छ सौमित्रे सीता त्वाम् अनुगच्छतु पृष्ठतोऽहं गमिष्यामि त्वाञ्च सीताञ्च पालयन् अन्योन्यस्येह रक्षां कर्तव्या पुरुषर्षभा न हि तावदतिक्रान्तां सुकरा काचन क्रियाम् अद्य दुःखं तु वैदेहे वनवासस्य वेत्स्यति प्ररष्टजनसम्बाधं क्षेत्रारामविवर्जितं विषमं च प्रभातं च वनं ह्यद्य प्रवेक्षते श्रुत्वा रामस्य वचनं प्रतस्ते लक्ष्मणोऽग्रतः अनन्तरं च सीताया राघवो रघुनन्दनः गतन्तु गङ्गा परपारमाशु रामं सुमन्त्रः प्रततं निरीक्ष्य अध्वप्रकर्षाद् विनिवृत्तदृष्टे मुमोच बाष्पं व्यतितस्तपस्वी स लोकपालप्रतिमप्रभावां तीर्त्वा महात्मा वरदो महानदीं ततः समृद्धान् शुभसस्यमालिनः क्रमेण वत्सान् मुदितानुपागमत् तौ तत्र हत्वा चतुरो महामृगान् वराहमृषं प्रशतं महारुरुम् आदाय मेध्यं त्वरितं बुभुक्षितौ वासाय काले ययतुर्वनस्पतिं तौ तत्र हत्वा भरतो महामृगान् वराहमृषं प्रशतं महारुरुम् आदाय मेध्यं त्वरितं बुभुक्षितौ वासाय काले ययतुर्वनस्पतिम् इति श्रीमद् रामायणे अयोध्याकाण्डे 52 सर्गः श्रीसीतालक्ष्मणभरतशत्रुघ्नसमेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।